ओम श्री गुरुभ्यो नमः। हरि ओम। इच्छन्ति त्वा सौम्यासः सखायः शृण्वन्ति सोमं दधाति प्रजांसि तितिक्षन्ते अभिषस्तिं दनानाम् इन्द्र त्वत् आकः च नहि प्रकेतः नातिः दूरे परमा चितरजांसि आतु प्रयाहि हरिवः हरिभ्याम् स्थिराजा वृष्णे सबाना कृता इमा युक्ताः ग्रावाणः संविधाने अग्नौ इन्द्राः शिप्राः मघवः तरुत्रः महाव्रहातः तु कूर्मिर्घावान् यत् उग्रहाधाः बाधितः मृत्येषु क्वात्यातिः वृषभवीर्याणि त्वं हि स्म च भगिन् अच्युतानि एकाः वृत्राचरासि जिघ्नमानः तवाद्या वा पृथिवीति पर्वतासः अनो व्रताय निमिता इव तस्थो उत अभारे पुरुहूता श्रवाः भिः एकाः दृढम् अवदः वृत्रः सन् मेति चित् इन्द्रोदासि इति अपारे इति यत् संग्रह्णाः मघवन् काशी इत ते प्रासूतेः इन्द्र प्रवता हरेभ्यां प्रातेः वज्राः प्रमृणन् येतो शत्रुओ न दहि प्रतीचः अनूचः पराचः विश्वं सत्यं कृणे विष्टम् अस्तो यस्मै धायुः अदधाः मर्त्याद अभक्तं चित् भरतेः गेह्यं सह भद्रातेः इन्द्रसुमतिः घृताची सहस्रदाना पुरुहूता रातिः सह दानं पुरुहूता क्षिगन्तम् अहस्तम् इन्द्रासं पिनककुणारुम् अभिवृत्रं वर्धमानं पियारुम् अपादम् इन्द्र तपसा जघन्स निसामनाम् इशिराम् इन्द्र भूमिं महीम् अपारां सदाने सत्थ स्तब्धात् द्यां वृषभः अन्तरिक्षम् अर्षन्तु आपाः त्वरा इह प्रसूताः अलातृणः बलः इन्द्रव्रजः गोः पुराहन्तोः भजमानः वि आर स्वगान् पथः अकृणोत् निः अजे गाः प्र आवन् वाणीः पुरुहूतं धमन्तीः एकाः द्वैति वसुमती इति वसुमती समीची इति समीची इन्द्राः आपप्रभु पृथिवीम् उत द्याम् उत अन्तरिक्षात् अभिनः समीके यशः रथीः सयुजाः शूरावाजान् दिशाः सूर्याः नामिनाति प्रादिष्टाः दिवे दिवे हर्यश्व प्रसूताः संयत आनट अध्वानः आत् इत अश्वैः विमोचनं कृणुते तत् तो अस्य द्रक्ष्यन्ते उषसाः यामन् अक्तोः विवस्वत्याः मही चित्रम् अनीकं विश्वे जानन्ति महिना इत अगात् इन्द्रस्य कर्म सकृता पुरोणि भी ज्योतिः निहितं भक्षणासु आमा पक्वं चरति बिभ्रति गौः विश्वं स्वाद्म संहृतं श्रियायां यत् सिंहम् इन्द्राः अदधात् भोजनाय इन्द्र दृह्य राम कोशाः भुवन् यज्ञाज शिक्षा गणते सखेभ्यः दुः माधवाः दुः एवाः मर्त्यासः निषङ्गिनाः रिपवाः हन्त्वा सह संघोषाः शृण्वे अवमैः अमित्रैः जहीनि येषु अशनिं तविष्ठान् पृष्ठादिहिम् अधस्तात् वीरुज सहस्व जहीरक्षाः मघवन् रन्धयस्व उत वृहरक्षाः सह मूलम् इन्द्र पृष्ठ मध्यं प्रति अग्रं श्रेणीः आकीवातः सरलोकं चकर्थ ब्रह्म विषेतपोषिं हेतिम् अस्य स्वस्तरेः वाजिभिः च प्रणेतरिति प्रणेतः संयत् महीः इषाः आसत्सि पूर्वीः राजः वन्ताराः बृहतः स्याम अस्मीति अस्तो भगाः इन्द्र प्रजावान् आनः भराभगम् इन्द्राद्युमन्तं नीतेः देष्णस्य धीमहि प्ररेके पूर्वः एव पप्रथिः कामाः अस्मीति तम् आपृण वसुपतेः वसूनाम् इमं कां मन्ददा गोभिः अश्वैः चन्द्रवता राधासा पप्रथाः च स्वः यवाः मतिभिः तुभ्यं विप्राः इन्द्राजावाहाः कुशिकासाः अक्रन् आनः गोत्रा दर्भिः गोपतेः गाः सम् अस्मभ्यं सनयाः इन्तो वाजाः विवक्षाः असे वृषभ सत्य शुष्मः अस्मभ्यं सो मघवन् बोधि गोदाः शुनं हुवेम मघमानम् इन्द्रम् अस्मिन् भरेः नृतामं वारसातो शृण्वन्तम् उग्रम् उतरे समत् उग्रम् शृण्वन्तम् उग्रम् उतरे समत् सो घन्तं वृत्राणि संजितं धनानां
शासात् वह्निः दुहितुः नप्त्यं गात् विद्वान् ऋतस्य दीधीतिं सपर्यन् पिता यत्र दुहितुः सेकं रञ्जन् संशग्म्येन मनसा दधन्वे न जामरे तान् वाह रिक्थम् अरेक चकार गर्भं सनितुः निधानं यदि मातरः जनयन्ता वह्निम् अन्यः कर्ता सुक्रतोः अन्यः रुन्धन् अग्निः जग्निः जुह्वारे जामानः महः पुत्रान् अरुषस्य प्रत्यक्षे महान् गर्भः मही आजातम् येषाम् मही प्रवृतहरि अश्वस्य यज्ञैः अभिजयित्रीः असजन्त स्पधानं मही ज्योतिः तमसः निः अजानन् तं जानतीः प्रति उत आयन् उषसाः पतिः गवाम् अभवत् एकाः इन्द्राः बीळो सतीः अभिधीराः अतृन्दन् प्रातः अहिन्वन् मनसा सप्त विप्राः विश्वाम् अविन्दन् पथ्यां ऋतस्य प्रजानन् इत तानमसा आविवेश विदत यदि सरमः रुग्नम् अद्रेः मही पाथाः पूर्वीं सध्याक करति कः अग्रं नयत स्वपदी अक्षराणाम् अच्छारवं प्रथमा जानति गात् अगच्छत उङ्गिते विप्रतमः सखियन् असोदगत सुकृतेः गर्भम् अद्रेः ससान मर्याः रिवभिः मखस्यन् अथ अभवत् अङ्गीराः सद्यः अर्चन् ततः सातः प्रतिमानं पुरः भूः विश्वा वेद जनीमा हन्ति शुष्णं प्राणः दिवः पदवीः गव्योः अर्चन् सखा सखीन अमुञ्चत निः अबध्यात् निगव्यता मनसा सेदुः अर्कैः कृण्वानासाः अमृतत्वार गातुम् इदं चित नो सदानं भूरि येषाम् येन मासान् असीसासन् ऋतेन सम्पश्यमानाः अमदन् अभिस्वं पजाः प्रत्नस्य रेता सह दुःखानाः वीरोदासि इति अतपत् घोषाः येषां जाते निःस्थाम् अदधुः घोषो वीरान् सह जातेभिः वृत्रः सह इत उङ्गिति हव्यैः उत उत्सृजाः असृजता सुरिकभिः असृजता सुरिक वृत्रः सह जातेभिः वृत्रः सह इत उङ्गिति हव्यैः उत उत्सृजाः असृजता सुरिकभिः सह जातेभिः वृत्रः सह इत उङ्गिति हव्यैः उत उत्सृजाः असृजत इन्द्राः अर्कैः असृजत इन्द्राः अर्कैः रोचे अस्मिः घृतवात् भरन्ति मधु स्वाद्न दुहे जैन्याः गौः पित्रे च्युत चक्रुः सदानं सम् अस्मिः मही त्विषिमत प्रताः वीहीख्यन् वे स्कम्भन्ताः स्कम्भानेन जनित्रीति आसीनाः ऊर्ध्वं रभसं वीमिन्वन् मही यदि धिषणाः शिष्टथे धात् सद्यः पृथं वेध्वं रोदस्योः गिराः यस्मिन् अनवद्याः समीचीः विश्वाः इन्द्र आजातवीशीः अनुक्ताः मही आतेः सख्यं अश्मे शक्तिः आवृत्राग्ने नियुताः इंति पूर्वीः मही स्तोत्रम् अवाह अगन्म सूरेः अस्माकं सोमघवन् बोधि गोपाः मही क्षेत्रं पुरो चन्द्रं विविद्वान् आतु इत सखेभ्यः चरथं समैरत इन्द्राः नृभिः अजनत दीद्यानः साकं सूर्यम् उषसं गातुम् अग्निम् अपहाचित एषः वेध्वाः दमूनाः प्रासद्भीचीः असृजत विश्वचन्द्राः मध्वाः पुनानाः कविभिः पवित्रीः द्योभिः हिन्वन्ति अक्तुभिः धनुत्रीः अनुकृष्णेति वसुधिति इति वसुधिति जिहाते इति उभेति सूर्यस्य महनः गिरत्र इति परियततेः महिमानं व्रजध्यै सखाजः इन्द्रकाम्याः रजिप्याः पतिः भववृत्रहन् सोनृतानां गिरां विश्व आरोह वृषभः वजः धाः तम् अंगिरस्वत नमसा सुपर्यन् नव्यं कृणोमि सन्यासे पुरा जान् जुहः वीयाहि बहुलाः अदेवीः स्वा अरिति स्वाहा च नः मघवन् सातरे धाः मिहः पावकाः प्रताताः अभूवन् सुस्ते नः विप्रहि पारम् आसाम् इन्द्र त्वं रथिरः पाहि नः ऋषः मक्षो कृणिः गोजितः नः अदेदिष्टा वृत्रः गोपतिः गाः अन्तरिति कृष्णान् अरुषैः धामभिः गात् प्रसूनृता दिशमानः ऋतेन दुरः च विश्वाः अवृणोत् अपस्वाः
इंद्र सोमं सोमपतेः पिब इमं माध्यं दिनं सबानं चारो यत् ते पपृच्छा शिप्रेति मघ प्रपृच्छा मघ प्रपृच्छा शिप्रेति मघवन्नर्जीषिन्न विमुच्य हरीति ह मादगस्व गो आहाशिरं मंथिनम् इंद्र शुक्रं पिब सोमं ररिमातेः मदाय ब्रह्म कृतः मारुतेन गणेन स जोष आह रुद्रैः त्रिपत् आबृहस्व ये ते शुष्मम् एतवीषीम् अवर्धन् अर्चन्तः इन्द्रामरुताः ते ओजाः माध्यन्दिने सदाने वज्रहस्ता पिब रुद्रेभिः स गानः सुक्षिप्र ते इत नो अस्या मधुमत विविप्रेः इन्द्रस्य शरद्धाः मरुताः ये आसन् येभिः वृत्रस्य इषितः विवेद अमर्मणाः मन्यामानस्य मर्म मनुष्वत इन्द्रासवानं जुषानः पिब सोमं शश्वते वीर्याय सह आवृत्स्व हरि अश्वयज्ञैः सरण्योभिः अपः अर्णासि सरसि त्वम् अपः यत् हा वृत्रं दघन्वान् अत्यान् इव प्रअसृजः सर्तवै आदौ जयानम् इन्द्राचरातापथेन वव्रिवांसं परिदेवीः यदेवं यजामः इत नमसा वृद्धम् इन्द्रं बृहन्तं विश्वम् अदरं युवानं यस्य प्रिय इति ममतोः यज्ञस्य न रोदासि इति महिमानं ममाते इति इन्द्रस्य कर्म सुकृता पुरोनि व्रतानि देवाः न मिनन्ति विश्वे दाधारयः पृथिवीं द्याम् उत इमां ददान सूर्यं उषसं सोदं सा आह अद्रोघ सत्यं तव तत् महे त्वं सद्यः यत् जातः अपि बह सोमं न द्यावाः इन्द्र तपसाः ते ओजाः न अहा न मासाः शरदाः वरन्त त्वं सद्यः अपि बह जातः इन्द्रामदाजा सोमं परमे विओमन् यत् द्यावा पृथिवीति अविवेशीः अथ अभवः पूर्व्यः कारुद्धाजाः हन्न अहिं परिशयानम् अर्णाः ओजानमानं त्वविजाता तव्यान् न ते महे त्वम् अनुभूत अधाद्यौः इत अन्यरास्फिग्याक्षाम् अवस्थाः यज्ञः हि ते इन्द्रवर्धनः भूत उत प्रियः सुत सोमः येधः यज्ञेन यज्ञम् अवयज्ञः सन्न यज्ञः ते वज्रम् हत्ये आवत यज्ञेन इन्द्रम् अवसा आचक्रेः अर्वाक एनं सुम्नाय नव्यासे ववृत्याम् यः स्तोमेभिः ववृधे पूर्वेभिः यः मध्यमेभिः उत नूतनेभिः विवेश यत् महाधिशनः रुदानस्तभिः पुरा पार्यात् इन्द्रम् अम्हसः यत्र पीपरत् यथा नः नावा इव यान्तम् उभये हवन्ते पूर्णः अस्य कलशः स्वाहा सेक्ता इव कोशं सिसिचेः पिबद्धि त्वम् उङ्गिति प्रियाः अववृत्रन् मदाज प्रदक्षिणत अभिसोमः सह इन्द्रम् न त्वः गभीरः पुरुहूता सिन्धोः न अद्राजः परिसन्ताः वन्त इत्था सखेभ्यः इषितः यत् इन्द्र आदृढं चित अरोचः गव्यम् ऊर्वम् प्रपर्वतानाम् उशतीति उपस्थात् अश्वेः जिवेत्यश्वेः इव विसीते इति विसीते हासमाने इति गावा इव शुभ्रे इति मातरः रिहाने इति विपाटे शतुद्रीपदा सा जवेते इति इन्द्रे एषिते इति इन्द्र इषिते प्रसवं भिक्षामाने इति अच्छा समुद्रं रथ्या इव रासः समाराणे इति समाराणे ऊर्मिभिः पिन्वामाने इति अन्यावाम् अन्याम् अपि इति शुभ्रे इति शुभ्रे इति अच्छा सिंधुं मात्र तामाम् अजासं विपहाशम् उर्वीं सुभगाम् अगन्म वत्सम् एव मातरः संरिहाने इति संरिहाने समानं योनिम् अनुसञ्चरन्ति इति संचरन्ति येना वजं पजासा पिन्वामानाः अनो योनिं देव कृतं चरन्तीः न वर्तवे प्रसवः सर्ग तक्तः किं यः विप्राः नद्याः जोहवीति तमध्वं मेहे वचसे सौम्याय ऋतवरीः उपमुहूर्तम् एवैः प्रसिन्धुम् अच्छा बृहति मनीषा अवस्युः अह्वेः कुशिकस्य सोनुः इन्द्राः अस्मान् अरदुत भद्रबाहुः अप अहन्न वृत्रं परिधिं नदीनां देवः अनगत सविता सुपानिः तस्य वजं प्रसवेयामः उर्वीः प्रवाच्यं शश्वथा वीर्यं तत् इन्द्रस्य कर्म यत् अहिं विपृष्टत विवज्रेण परिसदः जघान आयन् अजानम् अप देवः अनगत सविता सुपानिः तस्य वजं प्रसवेयामः उर्वीः प्रवाच्यं शश्वथा वीर्यं तत् इन्द्रस्य कर्म यत् अहिं विपृष्टत
विभद्रेण परे सदाः जघान आयन् आपाः अयानम् इच्छमानाः एतत् वचः जरितः मा अपि मृष्टाः आयत् तेः घोषात् उत्ताराजुगानि घोषान् उत्ताराजुगानि उक्थेषु कारो इति प्रतिनः जुषस्व मा नहानि करिति कः पुरुषात्र नमः ते ओ इति सुस्वरः कारवेशनोत जुवः दूरात् अनासार्थेन नीसो नमध्वं भवत सुपाराः अधः अक्षाः सिन्धवः स्रोत्याभिः आतेः कारो इति श्नवम पुच अंसि यथा दूरात् अनासार्थेन नीतेः नंसिः पीप्याना इव योषा मर्यः इव कन्या शश्वचैतैति ते यत् अङ्गत्वः भरताः संतरेजः गव्यन् ग्रामाः इषतः इन्द्रज्योतः अर्षात् प्रसवः सर्ग तक्तः आवः वृणेः सुमतिं यज्ञानाम् अत आर्षः भरताः गव्यवाः समभक्ता विप्राः सुमतिं नदीनां प्रापिन्बद्धं यशगन्तीः सुराधाः आवक्षणाः प्रणध्वं याता शेभम् उत वः ऊर्मिः शम्याः हन्तो आपाः योक्त्राणि मुञ्चता मा अदुः कृतो वियेन स अग्न्योषूणम् अरताम् इन्द्राः पोभित् अतिरत दासम् अर्कैः विदुत् वासहो दिनामानः विशत्रून् ब्रह्मज्योतः तन्वः वृधानः भूरि दात्रः अपृणत् रोदासि इति उभेति मखस्यात् हेतविषस्य प्रज्योतिं यर्मि वाचम् अमृताय भूषन् इन्द्राक्षितीनाम् असीमानोषीणां विशां देवीनाम् उत पूर्वयाव इन्द्राः वृत्रम् अवृणोत् शर्धनीतिः प्रमायिनाम् अमिनात् वर्पनीतिः हन्नविं संषधाकवनेषु आविहेधेनाः अकृणोत् राम्यानाम् इन्द्राः स्वः साः जनयन् अहानि जिगाद उशिकभिः वृतानाः अभिष्टिः प्र अरोचगत मनवे केतुम् अह्नाम् अविन्दत् ज्योतिः मनवे ज्योतिः महतेरणाज बृहतेरणाज इन्द्राः तुडाः बर्हणाः आवेश नृपत तथा नः नर्यः पुरोणि अचेत गतधिजाः इमाः दरित्रे प्र इमं वर्णम् अतिरत शुक्रम् आसाम् महः महानि पनयन्ति अस्या इन्द्रस्य कर्म सकृता पुरोणि वृजनेन वृजिनान् सम्पिपेश माराभिः दस्योः न अभिभूति ओजाः यथा इन्द्राः मह्नावरीवः चकार देवेभ्यः सुतपातहे चर्हणे प्राः विवस्वातः सदाने अस्यातानि विप्राः उक्षेभिः कवचाः गृह्णन्ति तत्र सहं वरेण्यं सह दां सत्वां संस्वाह अपः च देवीः रसानाजः पृथिवीं द्याम् उत इमाम् इन्द्रं वदन्ति अनोधीरानासः सान अत्यान उत सूर्यं सान इन्द्राः सान पुरभोजा संगां हिरण्यम् उत भोगं सान हत्वे तस्यो न प्र आर्यं वर्णम् आवत इन्द्राः ओषाधीः असनोत् अहानि वनस्पतीन् असनोत् अन्तरिक्षं भेद बलं नुणदे विवाचः अथ अभवत् दमिताभिक्रातूनां तिष्ठ हरि इति रथे आयुज्यमाना याहि वायुः न नियुतः नः अच्छा पिबासि अन्धाः अभिसृष्टः अस्मीति इन्द्र स्वाहा ररिमातेः मदाय उप अजिरा पुरुहूताय सप्ति इति हरि इति रथस्याधुः सो आयुनज्मि द्रवत यथा सम्भृतं विश्वतः चित् उप इमं यज्ञम् आवहातः इन्द्रम् उपोयिते नगस्वावशाना तपोः उपा उत यिम् अबात्वं वृषभा सुधा वः प्रसेताम् अश्वः विमुच इह शोना दिवे देवे सदृशीः अद्धिधानाः ब्रह्मणातेः ब्रह्म युजा युनज्मे हरीति सखाजा सधमादे आशो इति स्थिरं रथं सुखम् इन्द्र अधितिष्ठन् माते हरीति वृषाना वीत पृष्ठा अति आजाहे श्वातः वजं तेः अरं सुतेभिः कृणवाम सोमैः तव अजं सोमाः त्वम् आहि अर्वाङ्ग शश्वतत्तमं सुमनाः अस्या पाहि अस्मिन् यज्ञे बर्हिषि आनि सद्य दितिष्व इमं दशरे इन्दुम् इन्द्र स्तीर्णं तेः बर्हिः सुतः इन्द्र सोमाः कृताः धानाः अत्तावेते हरिभ्यां सुतोकसे पुरुषाक आजा वृष्णेः मरुत्वा ते तुभ्यं व्राता हवींषि इमं नराः परवाताः तुभ्यम् आपाः सम् इन्द्रागोभिः मधुमन्तम् अक्रन्
तस्य आगत्य सुमनाः ऋष्वा पाहि प्रजानन् विद्वान् पथ्याः अनुस्वाहा यान अभदः मरुतः इन्द्रा सोमेः ये त्वाम् अवर्धन् अभावन् गणः तेभिः एतं सजोषाः वापशानः अग्नेः जिह्वजा सोमम् इन्द्रा पिब स्वधजा च्युत सुतस्य अग्नेः वः पाहि जिह्वजा यत्र अध्वर्योः वः प्रयातुं शक्रहस्तात् होतोः वः यज्ञं हविषाः जुषस्व इमाम् अङ्गितेषु प्रभृतिं सातुडेधाः शश्वत ओतिभिः यादामानः सुते सोते वृद्धेः वर्धानेभिः यः कर्मभिः महद्भिः श्रोतः भूत इन्द्र आजा सोमाः प्रदिवः विदानाः ऋभुजेभिः वृषपर्वाभिहाजाः प्रयम्यमानान् प्रतीसो गृभाजा इन्द्रा पिबा बृहद्धो तस्या वृष्णाः पिबा वर्धस्व तव घसुतासाः इन्द्रा सोमासः प्रथमाः उत इमे यथा अपि पः पूर्व्यान् इन्द्रा सोमान् एव पाहि पन्याः नबीयान् महान् नबीयान् अद्यानबीयान् महान् अमत्रः विदुनेः विरप्षि उग्रं शवाः पत्युतेः धृष्णो ओजाः न अह व्याचा पृथिवी च न एनम् इत सोमासः हरि अश्वम् अवन्दन् महान् उग्रः वृथिः वीर्याजासम् आचक्रे वृषभः काव्येन इन्द्रः भगः वारदाः अस्या गावाः प्रादायन्तः दक्षिणाः अस्या पूर्वीः प्रायत सिन्धावः प्रसवम् यथा आयन् आपाः समुद्रं रथ्या इव जग्मुः अतः चित इन्द्राः सदासः वरीयान् इत जिहिं सोमाः प्रणति दुग्धः अंशः समुद्रेण सिन्धावः रादामानाः इन्द्र आजा सोमं सोतं भरन्तः अंशं दुहन्ति हस्तिनाः भरित्रैः मध्वाः पुनन्ति धारारा पवित्रैः हृदाः एव क्षजाः सोमधानाः समीमिति व्याचा सदाना पुरोणि अन्नायत इन्द्राः प्रथमा वि आशा वृत्तं जघन्वान् अवृणीत सोमम् आतो भरामाकीः एतत् परिस्थात् विद्माहि त्वः वसुपतिं वसो नाम इन्द्र इत तेः माहेनं दत्रम् अस्ति अस्मभ्यं तत् हरि अश्वा प्राइन्धि अस्मीति प्राइन्धि मघवन्न रजेशिन्न इन्द्र राजः विश्ववारस्य भूरेः अस्मीति शतं शरदाः जीवसे धाः अस्मीति वीरान् शश्वतः इन्द्र शिप्रन्न वार्त्र हत्याजा शवासे पृतना सह्य आजा च इन्द्र त्वः आवर्तजांसि अर्वाचीनं सूतेः मनाः उत चक्षोः शतकृतो इति शतकृतो इन्द्र कृण्वन्तो वाघताः नामानि तेः शतकृतो इति शतकृतो विश्वाभिः एमः इन्द्र अभिमाति सह्ये पुरस्तुतस्य धामभिः शतेन महरामसि इन्द्रस्य चर्हणि धृताः इन्द्रं वृत्ताजा हन्तावे पुरोहूतम् उपब्रुवे धरेषु वाज सातजे वाजेषु ससहिः भवा त्वाम् इमः शतकृतो इति शतकृतो इन्द्र वृत्राजा हन्तावे निम्नेषु पृतनाज्ये पृच्छतोर्षु शवः सोच इन्द्र साक्ष्व अभिमातिषु युष्मिन् तामं दह ऊतजे द्युम्निनं पाहि जाग्रविम् इन्द्र सोमं शतकृतो इति शतकृतो इन्द्रियाणि शतकृतो इति शतकृतो जातेः जनेषु पञ्चसु इन्द्र तानि तेः आवृणे अगन्न इन्द्राश्रवः बृहत् द्युम्नं दधिष्व दुस्तरम् उत तेः शुष्मं तिरामसि अर्वावतः नः आगहि अथो इति शक्रापरावतः उङ्गिति लोकः जहातेः द्रिवः इन्द्र इह ततः आगहि अभीतष्टा इव दिधिरा मनीषाम् अत्याह न वाजे सुधुरः जिहानः अभिप्रियाणि मनमृषते पराणि कवीन इच्छामः संतृषे सुमेधाः कवीन इच्छामि संतृषे सुमेधाः इना उत पृच्छाजनीम कवीनां मनः धृताः सुकृताः तक्षताद्याम् इमाः अङ्गिते तेः प्राज्ञाः वर्धमानाः मनः वाताः अधानो धर्माणि ग्मन् निसिहिम् इत अत्र गुह्यादधानाः उत क्षत्राजा रोदासि इति सम् अञ्जन् सम्मात्राभिः ममिरे एमुः उर्वीति अन्तः महीति समृते इति समृते धारासे धुरितिधो तिष्ठन्तं परे विश्वे अभूषन् श्रियः वसानः तरते स्वरोचिः महत् ऋते वृष्णाः असोरस्य नाम विश्वरूपः अमृतानि तस्थौ असोत पूर्वः वृषभः ज्याजान इमाः असोत पूर्वः वृषभः ज्याजान इमाः अस्या शुरुधः सन्ति पूर्वीः दिवः नपातः विदुतस्य दिभिः क्षत्रं राजानः प्रादिवः दधाते इति
त्रीणि राजानः विदथे पुरोणि परि विश्वानि भूषतः सदांसि पश्यम् अत्र मनसा जघन्वान् वृते गन्धर्वान् अपि वारुकेशान् तत इत नो अस्या वृषभस्याधेनोः आनामभिः सक्म्यं गोः अन्यत सूर्यं वसानाः निमायिनाः ममिदेः रूपम् अस्मिन् सवितुः नकीः मे हिरण्यरीम् अमतिं यामशिश्रेत् आसु स्तुतिरोदासि इति विश्वमिन्दे इति विश्वम् इन्दे अपि इव योषा जनीमानि वव्रे इवं प्रत्नस्य साधुतः महा इत देवी स्वस्तिः परि नः स्यातम् गोपाजिह्वस्य तस्थुषाः विरूपा विश्वे पश्यन्ति मायिनाः कृतानि इंद्रम मतिः हृदः आवच्यमाना अच्छापतिं स्तोम तष्टा जगाति या जाग्रेभिः विदथे शस्यमाना इंद्र इत तेह जाजाते विद्धि तस्य दिवः चित आपूर्व्या जाजामाना वी जाग्रेभिः विदथे शस्यमाना भद्रावस्त्राणि अर्जुनावसाना सा इयम् अस्मीति सन जापित्र्याधीः माचित अत्र रमसोह सूता जिह्वाजाः अग्रं पतत् आहे अस्तात् उपवंशे जाता मिथुना सचेते इति तमः अनातपोषा बुध्ने आईता नकीः एषां निन्दिता मर्त्येषु ये अस्माकं पितरः गोषो योधाः इन्द्राः एषां ब्रह्मिता माहीनवान् उत गोत्राणि ससुजे दंसनावान् सखाः यत्र सखेभिः नवैः अभिज्ञो आसत्त्वभिः गाः अनोमन् सत्यं तत् इन्द्राः दशभिः दशग्वैः सूर्यं विवेदातमासि क्षयन्तम् इंद्राः मथो संभृतं श्रियाजां पतवत विवेद शपवत नमे गोः हस्ते हस्ते तथे दक्षिणे दक्षिणवान् ज्योतिः वृणीता तमसः विद्वानन् आरे स्याम दुःपितात् अभीके इमाः गिराः सोमपाः सोम वृद्धा जुषस्व इन्द्र पुरोत्तमस्याकारोः ज्योतिः यज्ञाजा रोदासि इति अनुस्यात् आरे स्याम दुःपितस्य भूरेः भूरि हि तुरतः मर्त्यस्य पारासाः वसवः बर्हणावत इन्द्र त्वा हरिः ओम्।